श्री परमात्मने नमः। गुरुवायुपुराधीशं विष्णुं नारायणं हरिं वासुदेवं जगन्नाथं कृष्णं वन्दे जगद्गुरुम्। हरिः ओम्। श्रीगुरुभ्यो नमः। हरिः ओम्। శ్రీమన్నారాయణీయము దశమ స్కంధ పరిచ్ఛేదము 81వ దశకము. శ్రీకృష్ణుడు కాళింది మొదలగు కన్యలను వివాహమాడుట, నరకాసురుని వధించుట. స్నిగ్ధాం ముగ్ధాం సతతమపి తాం లాలయన్ సత్యభామాం యాతో భూయः సహ ఖలు తయా యాజ్ఞసేనీ వివాహం పార్థప్రీత్యై పునరపి మనాగాస్థితో హస్తిపుర్యాం శక్రప్రస్థం పురమపి విభో సంవిధాయాగతో భూః. భద్రాం భద్రాం భవదవరజాం కౌరవేణార్థ్యమానాం त्वद्वाचा तामाहृतकुहनामस्करी शक्रसूनुः तत्र क्रुद्धं बलमनुनयन् प्रत्यगास्तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः. तत्र क्रीडन्नपि च यमुनाकूलदृष्टां गृहीत्वा तां काळिन्दीं नगरमगमः खाण्डवप्रीणिताग्निः भ्रातृत्रस्तां प्रणयविवशां देवपैतृष्वसेयीं राज्ञां मध्ये सपदि जहृषे मित्रविन्दामवन्तीम्. सत्यां गत्वा पुनरुदवहो नग्नजिन्नन्दनान्तां बद्ध्वा सप्तापि च वृषवरान् सप्तमूर्तिर्निमेषात् भद्रां नाम प्रददुरथ ते देवसन्तर्दनाद्याः तत्सोदर्यां वरद भवतः सापि पैतृष्वसेयी. पार्थाद्यैरप्यकृतलवनं तोयमात्राभिलक्ष्यं लक्ष्यं छित्त्वा शफरमवृथा लक्ष्मणां मद्रकन्याम् अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथत्वं सुरपतिगिरा भौमदुश्चेष्टितानि स्मृता यातं पक्षिप्रवरमधिरूढस्त्वमगमो वहन्नङ्के भामामुपवनमिवारातिभवनं विभिन्दन् दुर्गाणि त्रुटितपृतनाशोणितरसैः पुरं तावत् प्राग्ज्योतिषमकुरुथाः शोणितपुरम् मुरस्त्वां पञ्चास्यो जलधिवनमध्यादुदपतत् सचक्रे चक्रेण प्रदलितशिरामंशु भवता चतुर्दन्तैर्दन्तावलपतिभिरिन्धानसमरम् रथाङ्गेन छित्त्वा नरकमकरोस्तीर्णनरकम्. स्तुतो भूम्या राज्यं सपदि भगदत्ते सतनये गजं चैकं दत्त्वा प्रजिघयिथ नागान्निजपुरीं खलेनाबद्धानां स्वगतमनसां 16 पुनः सहस्राणि स्त्रीणामपि च धनराशिं च विपुलम्. भौमापाहृतकुण्डलं तददितेर्दातुं प्रयातो दिवम् शक्राद्यैर्महितः समं दयितया द्युस्त्रीषु दत्तह्रिया हृत्वा कल्पतरुं वृषाभिपतितं जित्वेन्द्रमभ्यागमः तत्तु श्रीमददोष ईदृश इति व्याख्यातुमेवाकृथाः. कल्पद्रुं सत्यभामा भवनभुवि सृजन् व्यष्टसाहस्रयोषाः स्वीकृत्य प्रत्यगारं विहितबहुवपुर्लालयन् केलिभेदैः आश्चर्यान्नारदालोकितविविधगतिस्तत्र तत्रापि गेहे भूयः सर्वासु कुर्वन् दशदशतनयान् पाहि वातालयेश। श्रीहरये नमः।